दर्शनमानयतां सुशीलां भद्रं तवास्थितमुदीरजगाम विप्रः स्वप्ने च जागृति च पश्यति भक्तवर्यः त्वां सन्ततं तव वचो मधुरं शृणोति ऐश्वर्यमाशु लभतेऽपि च मुक्तिमेति त्वद्भक्तिमेव मम देहि नमो जगन्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। जय आदिपराशक्ति की जय। श्रुत्वा वधूभाग्यमरं कुमारो पृष्ठो भरद्वाज मुनिं प्रणम्य आपृच्छ्य मात्रा सह देवि सत्त्वां स्मरन् हृदेनापपुरं सुबाहोः स्वयं भूतमहीभुजां सह सभां प्रविष्टो हतवीर्निषन्नः कन्याकलापूर्णशशीगृहसौ इति आहोर्जनास्तव विवीक्षमाणाः वधू च तद्दर्शनवर्धिताः